ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं ह्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।
ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा। ॐ ह्लीं श्रीं ह्लीं बगिलामुखी सर्वतन्त्राणि मन्त्राणि यन्त्राणि नाशय नाशय ह्लीं स्वाहा।